श्रीमद्भागवतमहापुराणं तृतीयस्कन्धः अथ सप्तमोऽध्यायः। ஏழாவது அத்தியாயம் விதுரரது கேள்விகள். श्रीशुक उवाच एवं ब्रुवाणं मैत्रेयं द्वैपायनसुतो बुधः प्रीणयन्निव भारत्या विदुरः प्रत्यभाषत। विदुर उवाच ब्रह्मन् कथं भगवतः चिन्मात्रस्या विकारिणः लीलया चापि युज्येरन्निर्गुणस्य गुणाः क्रियाः क्रीडायामुद्यमोद्भस्य कामश्चिक्रीडिशान् यतः स्वतस्तृप्तस्य च कथं निवृत्तस्य सदान्यतः अस्राक्षीत् भगवान् विश्वं गुणमय्यात्ममायया तया संस्थापयत् एतद्भूयः प्रत्यभिधास्यति। देशतः कालतो योऽसौ अवस्थातस्वतोऽन्यतः अविलुप्तावबोधात्मा स युज्येताजया कथं भगवानेक एवैष सर्वक्षेत्रेषु अवस्थितः अमुष्य दुर्भगत्वं वा क्लेशो वा कर्मभिः कुतः एतस्मिन् मे मनो विद्वन् खिद्यते ज्ञानसङ्कटे तन्नः परानुदविभो कश्मलं मानसं महत्। श्रीशुक उवाच स इत्थं चोदितः क्षत्रा तत्त्वजिज्ञासुना मुनिः प्रत्याह भगवच्चित्तः स्मयन्निव गतस्मयः। मैत्रेय उवाच सेयं भगवतो माया यन्नयेन विरुध्यते ईश्वरस्य विमुक्तस्य कार्पण्यमुत बन्धनं यदर्थेन विनामुष्य पुंस आत्मविपर्ययः प्रतीयत उपद्रष्टुः स्वशिरश्छेदनादिकः यथा जले चन्द्रमसः कम्पादिस्तत्कृतो गुणः दृश्यते सन्नपि द्रष्टुः आत्मनो गुणः स वै निवृत्तिधर्मेण वासुदेवानुकम्पया भगवद्भक्तियोगेन तिरोधत्ते शनैरिह यतेन्द्रियोपरामोऽथ द्रष्ट्रात्मनि परे हरौ विलीयन्ते तदा क्लेशाः संसुप्तस्येव कृत्स्नशः अशेषसङ्क्लेशशमं विधत्ते गुणानुवादश्रवणं मुरारेः कुतः पुनस्तच्चरणारविन्द परागसेवारतिरात्मलब्धा। विदुर उवाच संचिन्नः संशयो मह्यं तव सूक्तासिना विभो उभयत्रापि भगवन् मनो मे सम्प्रधावति साद्वेदत्व्याहृदं विद्वन् आत्ममायायनं हरेः आपाद्यपार्थं निर्मूलं विश्वमूलं न यद्बहिः यश्च मूढतमो लोके यश्च बुद्धेः परं गतः तावुभौ सुखमेधेते क्लिश्यद्यन्तरितो जनः अर्थाभावं विनिश्चित्य प्रतीतस्यापि नात्मनः
तां चापि युष्मच्चरण सेवयाहं परानुदे। यत्सेवया भगवतः कूटस्थस्य मधुद्विषः रतिरासो भवेत्तीव्रः पादयोर्व्यसनार्दनः। दुरापाह्यल्पतपसः सेवा वैकुण्ठवत्मसु यत्रोपगीयते नित्यं देवदेवो जनार्दनः। सृष्ट्वाग्रे महदादीनि सविकाराण्यनुक्रमा तेभ्यो विराजमुद्धृत्य तमनुप्राविशत् विभुः। यमाहुराद्यं पुरुषं सहस्राङ्घ्रि उरुबाहुकं यत्र विश्व इमे लोका सविकाशं समासते। यस्मिन् दशविधः प्राणः सेन्द्रियार्थेन्द्रियस्त्रिवृत् त्वयेरितो यतो वर्णास्तद्विभूतिर्वधस्वनः। यत्र पुत्रैश्च पौत्रैश्च नप्तृभिः सह गोत्रजैः प्रजा विचित्राकृतय आसन्याभिरिदं ततं। प्रजापतीनां सपतिश्चक्लुपेकान् प्रजापतीन् सर्गांश्चैवानुसर्गांश्च मनून्मन्वन्तराधिपान्। एतेषामपि वंशांश्च वंशानुचरितानि च उपर्यदश्च ये लोका भूमेर्मित्रात्मजासते। तेषां संस्थां प्रमाणं च भूर्लोकस्य च वर्णय। तिर्यङ्मानुषदेवानां सरीसृपपदत्रिणां वदनः सर्गसंव्यूहं गार्भस्वेतद्विजोद्भिताम्। गुणावतारैर्विश्वस्य सर्गस्थित्यप्ययाश्रयं शुजतश्रीनिवासस्य व्याचक्षोदारविक्रमम्। वर्णाश्रमविभागांश्च रूपशीलस्वभावतः ऋषीणां जन्मकर्मादिवेदस्य च विकर्षणं यज्ञस्य च वितानानि योगस्य च पदः प्रभो नैष्कर्म्यस्य च साङ्ख्यस्य तन्त्रं वा भगवत्स्मृतं। पाकण्ठपदवैषम्यं प्रतिलोमनिवेशनं जीवस्य गतयो याश्च यावतीर्गुणकर्मजाः धर्मार्थकाममोक्षाणां निमित्तान्यविरोधतः। वार्ताया दण्डनीतेश्च श्रुतस्य च विधिं पृथक् श्राद्धस्य च विधिं ब्रह्मन् पितॄणां सर्गमेव च ग्रहनक्षत्रधाराणां कालावयवसंस्थितिं दानस्य तपसो वापि यच्चेष्टापूर्तयोः फलम्। प्रवासस्तस्य यो धर्मो यश्च पुंस उतापधि येन वा भगवान् स्तुष्ये धर्मयोनिर्जनार्दनः। सम्प्रसीदति वा येषां एतदाख्याहि चानघ अनुव्रतानां शिष्याणां पुत्राणां च द्विजोत्तम अनापृष्टमपि ब्रूयुः गुरवो दीनवत्सलाः। तत्त्वानां भगवंस्तेषां कदिता प्रतिसङ्ग्रमः तत्रेमं क उपासीरन् कौस्विदनुशेरते। पुरुषस्य च संस्थानं स्वरूपं वा परस्य च ज्ञानं च नैगमं यत्तद्गुरुशिष्यप्रयोजनं निमित्तानि च तस्येह प्रोक्तान्यनघसूरिभिः। स्वतो ज्ञानं कुतः पुंसां भक्तिर्वैराग्यमेव वा एतान् मे पृच्छतः प्रश्नान् हरेः कर्म विवित्सया। ब्रूहि मे ज्ञस्य मित्रत्वात् अजया नष्टचक्षुषः
सर्वे वेदाश्च यज्ञाश्च तपोदानानि चानग जीवाभयप्रदानस्य न कुर्वीरन् कलामपि श्रीशुक उवाच स इत्थमा पृष्टपुराणकल्पः कुरु प्रदानेन मुनिप्रदानः प्रवृद्धहर्षो भगवत्कथायां सञ्चोदितस्तं प्रहसन्निवाह इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे सप्तमोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। ओं श्रीकृष्णार्पणमस्तु। हरिः ओम्।